ऋषीन्द्रमिश्रा श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम् ॐ भगवन्नारायणाभिमतानुरूपस्वरूपरूप गुणविभव ऐश्वर्यशिलादि अनवधिकताशय असङ्ख्येय कल्याणगुणगणां पद्मावनालयं भगवतीं श्रियं देवीं नित्यानपायिनं निर्वद्यं देवदेव दिव्यमहिषीम् अखिलजगन्मातरम् अस्मन्मातरम् असरण्यसनम् अनन्यशरणं शरणं मां प्रपद्ये देवी उवाच देवदेव महादेव त्रिकालज्ञमहेश्वर करुणाकर देवेशा भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्मा श्रोतमिच्छामि तत्त्वतः ईश्वर उवाच देवि साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निधीनां नित्यदायकं समस्तदेव संसेव्या अणिमादिश्य सिद्धिदं किमित्र बहुनोक्तेन देवी प्रत्यक्षदायकं तव प्रीताद्य वक्ष्यामि समाहितमनःशृणु अष्टोत्तरशतशास्या महालक्ष्मीस्तु देवता क्लीं वेदपदमित्तिस्तं सत्तिस्तु भुवनेश्वरी अङ्गन्यासकरन्यास सैत्यादिप्रकीर्तितः जानं वन्दे पद्मकरं प्रसन्नवदनां सौभाग्यदां भाग्यदाम् अस्ताभ्यामभयप्रदमणिगणैः नानाविधैर्भूषितं भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिसेवितं కొబ్బరికాయ కొట్టుకొని వచ్చి